ओम क्षीरस्नानं समर्पयामि। क्षीरस्नानानन्तरे मोदकस्नानं समर्पयामि। ओम ओम ददिक्रावर्णो अकारिशं विष्णोरस्वस्य भाजिनः सुरभिनो मुखाकरतप्राण आयो पुंसितार्षतो दत्यास्नपयामि। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकर्णाय नमो बलविकर्णाय नमः। ज्ञानमयो विज्ञानमयोति सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं वयमयमेष्यति सर्वं जगदिदं वयप्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाहात्मधानि गुणप्रजातीतः त्वम् अवस्थाप्रजातीतः त्वं कालप्रजातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तिप्रजात्मकः आयोगिनो ध्यायन्ति नित्यम्। वर्णादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरं मनस्वारं परतरः अर्धेन तुलसितं तारेण रुद्धं एतत्तमनस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनस्वारस्तान्त्यरूपं बिन्दोत्तररूपं नादसन्धानं सगंहिता सन्तिः श्रीशा गणेशविद्या गणकऋषिः नितरद्गायत्रीश्चन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्।